श्रीसीतारामचन्द्राभ्यां नमः। श्रीहनुमते नमः। श्रीमद् आञ्जनेय भुजङ्गप्रयातस्तोत्रम्। ध्यानम्। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। बुद्धिर्बलं यशोधैर्यं निर्भयत्वम् अरोगता अजाड्यं वाक्पटुत्वं च हनुमत्स्मरणात् भवेत्। ॐ आञ्जनेयाय विद्महे वायुपुत्राय धीमहि तन्नो हनुमत् प्रचोदयात्। ॐ फ्रौं ॐ नमो हनुमते आवेशे आवेशे स्वाहा। ॐ हं हनुमते रुद्रात्मकाय हुं फट् स्वाहा। ॐ ऐं भ्रीं हनुमते श्रीरामदूताय नमः। ॐ ह्रीं हरिमर्कटमर्कटाय स्वाहा। प्रपन्नानुरागं प्रभाकाञ्चनाभं जगद्भीतिशौर्यं तुषाराद्रिधैर्यं तृणीभूतहेतिं रणोद्यद्विभूतिं भजे वायुपुत्रं पवित्राप्तमित्रं भजे पावनं भावनानेत्यवासं भजे बालभानुप्रभाचारुभासं भजे चन्द्रिकाकुन्दमन्दारहासं भजे सन्ततं रामभूपालदासं भजे लक्ष्मणप्राणरक्षातिदक्षं भजे तोषितानेकगीर्वाणपक्षं भजे घोरसङ्ग्रामसीमाहताक्षं भजे रामनामातिसम्प्राप्तरक्षं। कृताभीलनादं क्षितिक्षेप्तपादं घनक्रान्तभृङ्गं कटिस्थोरुजङ्घं वियव्याप्तकेशं भुजाश्लेषिताश्मं जयश्रीसमेतं भजे रामदूतम्। चलद्वालघातं भ्रमच्चक्रवालं कठोराटहासं प्रभिन्नाब्जजाण्डं महासिंहनादाद्विशीर्णत्रिलोकं भजे चाञ्जनेयं प्रभुं वज्रकायम्। रणे भीषणे मेघनादे सनादे सरोषे समारोपिते मेत्रमुख्ये खगानां घनानां सुराणां च मार्गे नटन्तं वहन्तं हनुमन्तमीडे। कनद्रत्नजम्भारिदम्भोनिधारं कनद्दन्तनिर्धूतकालोग्रदन्तं पदाघातभीताब्धिभूताधिवासं रणक्षोणिदक्षं भजे पिङ्गलाक्षम्। महागर्भपीडां महोत्पातपीडां महारोगपीडां महातीव्रपीडां हरत्याशु ते पादपद्मानुरक्तो नमस्ते कपिश्रेष्ठ रामप्रियो यः। सुधासिन्धुमुल्लङ्घ्यनाथोऽग्रदीप्तः सुधाचौषधिस्ताप्रगुप्तप्रभावं क्षणद्रोणशैलस्य सारेण सेतुं विना भूस्वयं कः समर्थ कपीन्द्रः। निरातङ्कमावेश्य लङ्कां विशङ्को भवानेन सीतातिशोकापहारी समुद्रान्तरङ्गादिरौद्रं विनिद्रं विलङ्घ्योरुजङ्घास्तु तामर्यसङ्घः। रमानाथ रामः क्षमानाथ रामः अशोकेन शोकं विहाय प्रहर्षं वनान्तर्घनं जीवनन्दावनानां विपाट्य प्रहर्षात् हनुमत्त्वमेव। जराभारतो भूरिपीडां शरीरे। निराधारणारूढगाढप्रतापे भवत्पादभक्तिं भवद्भक्तिरक्तिं कुरु श्रीहनुमत्प्रभो मे दयालो। महायोगिनो ब्रह्मरुद्रादयो वा न जानन्ति तत्त्वं निजं राघवस्य कथं ज्ञायते मादृशे नित्यमेव प्रसीद प्रभो वानरेन्द्रो नमस्ते। नमस्ते महासत्त्ववाहाय तुभ्यं नमस्ते महावज्रदेहाय तुभ्यं नमस्ते परिभूतसूर्याय तुभ्यं नमस्ते कृतं मर्त्यकार्याय तुभ्यं नमस्ते सदा ब्रह्मचर्याय तुभ्यं नमस्ते सदा वायुपुत्राय तुभ्यं नमस्ते सदा पिङ्गलाक्षाय तुभ्यं नमस्ते सदा रामभक्ताय तुभ्यं। फलश्रुतिः हनुमद्भुजङ्गप्रयातं प्रभाते प्रदोषेऽपि वाचार्धरात्रेऽप्यमर्त्यः पठन्नश्नतोऽपि प्रमुक्ताघजालं सदा सर्वदा रामभक्तिं प्रियाति सदा सर्वदा रामभक्तिं प्रियाति सदा सर्वदा रामभक्तिं प्रियाति। इति श्रीमद् आदिशंकराचार्य विरचितं श्रीमदाञ्जनेयभुजग्प्रयातस्तोत्रं सम्पूर्णम्।